श्वासस्यान्ते मनस्थाप्यं क्षणमेकं निराकुलं तत्र शान्ते समावेशे भैरवः स्फुरते स्वयम्। प्रश्वासान्ते यदा चित्तं विश्राम्यति न किञ्चन तदा शून्ये परे भावे स्वात्मा दीप्यति निर्मल। आयान्तं निर्गतं श्वासं यो जानात्यविभागत तस्य चित्तलयो नित्यं भवबन्धविनाशकः। बाह्यात् प्रविश्मानस्य श्वासस्यान्तर्गते पथि अहं भावविलासोऽयं लीयते शान्तचेतसः। न बलात् कुम्भकं कुर्यात् न श्वासं पीडयेन्मुने स्वभावस्थितप्राणस्य शान्तिः स्यादमृतोपमा। स्वयमेव यदा श्वासः क्षणमात्रं निरुध्यते तदा तत्क्षणबोधेन तत्त्वबोधः प्रजायते। मेरुमध्ये गतं प्राणं सूक्ष्ममार्गेण पश्यतः ऊर्ध्वशक्तिसमावेशात् चित्तं लयं निगच्छति। प्राणो यदा विलीयेत व्यापकाकाशरूपिणी देहभावो विनश्येत् चिन्मात्रम् अवशिष्यते। नादेन सह संयुक्तं प्राणन्योनुपश्यति नादान्ते शून्यमासाद्य स्वरूपेण प्रकाशते। सूक्ष्मं सूक्ष्मतरं प्राणं निश्चलात्मा यदा स्मरेत् तदा चित्तप्रसादेन शिवभावः प्रजायते। तीव्रे श्वासप्रवाहे अपि यो न साक्षित्वमुत्सृजेत् वेगशान्त्या स विज्ञेयः परमानन्दविग्रहः। यदा श्वासो न लक्ष्येत न बहिर्न च चान्तरे तदा निर्विकल्पभावे स्वात्मानम् अनुभवेत्। नासाग्रे स्पर्शमात्रेण प्राणं योऽनुपलक्षयत् एकाग्रचित्तसंयुक्तः सहजं योगमश्नुते। हृदि संस्थितमात्मानं प्राणरूपेण पश्यतः भावनातीतं तत्त्वं तत्र प्रकाशते। तरङ्गवत् यथा प्राण देहे संचरते सदा एवं दृष्ट्वा मनो याति शान्तं पूर्णसमुद्रवत्। यदा श्वासो मनो नास्ति न कर्ता न च साधनं तदा केवलभावेन शिवेवावशिष्यते। श्रूयमाणे बहिर्नादे चित्तं स्थाप्यं निराकुलं नादमात्रे लयं याति मनः शान्तं शनैः शनैः।
स्थितं शब्दं यः शृणोत्यविचारतः शब्दान्तरविलीनत्वात् स्वात्मन्येव प्रतिष्ठते। उत्पत्तौ शब्दमात्रस्य यः पश्यति सचेतनः शब्दपूर्वे स्थितं तत्त्वं क्षणमेकं प्रपश्यति। शब्दस्य क्षयकाले यत् शून्यं शान्तं प्रकाशितं तस्मिन् निवेशयेद्बुद्धिं स भैरवसमो भवेत्। नादेन सह संयुक्तं प्राणं योऽनुपश्यति प्राणनादैक्यबोधेन चित्तं लयं निगच्छति। अनाहुत निनादस्य सूक्ष्मध्वनिमुपासक नादान्ते लभते शान्तिं यत्र वाणी निवर्तते। मन्त्रं जपन् यदा साधुः अर्थं त्यक्त्वा स्थितो भवेत् शब्दमात्रे समावेशात् मन्त्रात् तत्त्वं प्रकाशते। उच्चारो विलयं याति मन्त्रे मन्त्रार्थवर्जिते। उच्चारातीतभावेन शिवभावः प्रजायते। ह्रस्वदीर्घस्वरादीनां स्पन्दनं यः प्रपश्यति स्वरस्पन्दे लयं याति चित्तं निश्चलतां व्रजेत। नादस्य स्पन्दमानस्य देहे सर्वत्र दर्शनात् देहभावो विनश्येत नादमात्रम् अवशिष्यते। गीतवाद्यस्वरेष्वेव रागद्वेषविवर्जित शुद्धश्रवणमात्रेण स योगी मुक्तिमाप्नुयात्। अकस्मादुपजाते शब्दे चित्तं यत्र न धावति तत्र तत्क्षणबोधेन स्वरूपं प्रतिपद्यते। शब्दं शब्देन न बाधेत् न विचारैर्न च स्मृते। शब्दे शब्दो विलीयेत शून्यभावो वशिष्यते। नादशक्त्या समाविष्टं यदा चित्तं स्थिरीभवेत् कर्ता भोक्ता विनश्येत् चिन्मात्रम् अवशिष्यते। नादो न मन्त्रो न ध्वानं न श्रोता न च शोधनं यत्र सर्वं विलीयेत् तद्भैरवपदं स्मृतम्। शब्दातीतं परं तत्त्वं
च घोषणम् यत्र वाणी मनो नास्ति स शिवः केवलः स्मृतः। विशालं व्योमनिरीक्षेत् निरालम्बनिरामयम् तत्र दृष्टो लयं याति चित्तं शून्यवस्थितम्। निरन्धकारमालोक्य दृष्टिं तत्र निवेशयेत् तमोऽन्ते स्फुरति ज्योति स्वयमेव निरञ्जना। दीपशिखा निरीक्षेत निश्चलं मनसा सह ज्योतिषीलीन दृष्टिः सन् अन्तर्ज्योति प्रपद्यते। दीप्तिरूपे विलीयन्ते यदा नामादिकल्पनाः रूपातीतं तदा तत्त्वं प्रकाशते निरामयम्। दृष्टिरूपेण नाम स्यात् न विचारो न कल्पना शुद्धदर्शनमात्रेण मनो याति निरञ्जनम्। भ्रूमध्ये स्थापयेत् दृष्टिं क्षणमेकं निराकुलः तत्र मध्यप्रकाशेन चिदाकाश प्रसीदति। नेत्रयोर्मीलने पश्चात् यज्ज्योतिः स्फुरति स्वयं तत्र चित्तनिवेशाशु स्वात्मदर्शनमाप्नुयात्। दृश्य विलीयेत द्रष्टाभावो यदा शनैः तदा केवलचिद्रूपम् अवशिष्यत् निरन्तरम्। दृश्यस्य चलने यत्र चित्तं न चलति ध्रुवम् तत्र स्थैर्यसमायोगात् भैरवत्वं प्रकाशते। प्रतिबिम्बं निरीक्षेत न स्वं नापि परं वपुः दर्शने दर्शकाभावः तत्र शान्तिः परा भवेत्। निमेषोन्मेषयोर्मध्ये यत्क्षणं स्फुरति ध्रुवं तत्र दृष्टे समावेशात् कालबन्धो विनश्यति। आकाशे निर्मले दृष्टौ विस्मृत्य सर्वकल्पनाः दृश्यद्रष्टृविभागोऽयं लीयते चिद्घनात्मकः। रूपं दृष्ट्वा यदा चित्तं रूपत्वं त्यजति क्षणात् रूपशून्ये स्थितं तत्त्वं स्वयमेव प्रकाशते। दीप्तिर्वा स्यात् तमो वा स्यात् उभयं यत्र दृश्यते तयोः साक्षिणि संस्थाय मनःशान्तिं निगच्छति। दृश्यं सर्वं वृषाभूतं दृष्टा चापि विलीयते यदा केवलचैतन्यं भाति तत्त्वं सनातनम्। न दृष्टिर्न च दृश्यं स्यात् न द्रष्टा न च दर्शनम्। यत्र सर्वं विलीयेत तच्छिवं परमं पदम्। देहे स्थित्वा स्वदेहस्य स्पर्शं ज्ञात्वा निराकुल
देहभावे लयं याति चित्तं शान्तं निरञ्जनम् स्पन्दनं समालोक्य निरन्तरमवेक्षते स्पन्दमात्रे विलीयेत मनःशुद्धे परात्मनि नाडीषु चलितं प्राणं सूक्ष्ममार्गेण पश्यतः शक्तिस्रोतः प्रवाहेण चित्तं लयं निगच्छति स्पन्दो यदा दृश्य सूक्ष्मतरशनैः तत्रैकाग्रं मनः कृत्वा शिवभावः प्रजायते शरीरं शून्यमालोक्य आकाशसम्मच्युतं सीमाभावविनाशेन स्वरूपं प्रतिपद्यते गमनागमनकालेषु देहचेष्टां विलोकयेत् कर्तृत्वं गलति तत्र साक्षिभावः प्रसीदति शयनासीनगात्रेषु यः साक्षित्वेन तिष्ठति स्थित्यस्थित्योर्विलासेन शान्तिं परमवाप्नुयात् उत्थिते कामवेगेऽपि शक्तिस्पन्दं निरीक्षयेत् स्पन्दे शुद्धे विलीयेत रागद्वेषविकल्पनम् सुखदुःखस्पर्शकाले देहभावं प्रपश्यति तत्र सम्यक् विवेकेन भेदभावो विनश्यति शीतोष्णादिसमायोगे समत्वेन व्यवस्थितः अनुभूतेर्विलासेन चित्तं निश्चलतां व्रजेत् क्षुधा तृष्णादिवेगेषु प्राणचेष्टा निरीक्षये वेगक्षये समुत्पन्ने शान्तिरन्तप्रकाशते गुरुत्वलाघवभावेन देहं यः समवेक्षते भावाभावे समं दृष्ट्वा स्वात्मानं प्रतिपद्यते मेरुमध्ये समुत्थाय ऊर्ध्वं याति यदा प्राण शक्त्युत्कर्षसमायोगात् चित्तं शून्ये प्रतिष्ठते देहसीमान्तविच्छेदे यदा व्योमसमो भवेत् अन्तर्बहिर्विभागोऽयं लीयते चिद्घनात्मकः देहो नाहं न मे देह इति निश्चयवान् यदा देहाध्यासविनाशेन भैरवत्वं प्रकाशते देहे शक्तो लये प्राप्ते न स्पन्दो न च धारणा यत्र केवलचैतन्यं तच्छिवं परमं पदम् उदिते विचारसंज्ञाने चित्तवृत्तिं विलोकयेत् दृश्यमाने विचारोऽयं स्वयमेव विलीयते यथा मेघानभो मध्ये आगच्छन्ति गच्छन्ति च तथा विचारान् पश्यन्त न लिप्यन्ते कदाचन विचारस्योदये यत्र अहं भाव प्रजायते तमेव पश्यतो धीर
अहं भावो विनश्यति विचारयोर्मध्ये यत् क्षणमेकं निरञ्जनं तत्र बुद्धिं निवेशाशु शान्तिं परमवाप्नुयात्। विचारान्ते यदा शून्यं निर्विकल्पं प्रकाशते तस्मिन् स्थित्वा पुनर्नैव मनसञ्चरति ध्रुवम्। क्रोधकामभयादीनाम् उदये समवेक्षते भावमात्रे स्थिते तत्र विकल्पो न प्रवर्तते। संशयो भूतचेतस्य द्विधा भावे प्रपश्यत संशयस्यापि साक्षित्वे निर्णयो न प्रवर्तते। स्मृत्युत्पत्तौ समालोक्य स्मृतिरूपं क्षणं स्थितं स्मृतिक्षये समुत्पन्ने शून्यभावः प्रकाशते। निद्राया समुपस्थाने यत्क्षणं जागरूकता तत्र चेतसि लीनत्वे स्वरूपं प्रतिपद्यते। प्रबोधे प्रथमस्पन्दे यदज्ञानं विनश्यति तत्रैव चेतनालोके शिवभावः प्रकाशते। चित्तं चित्तेन पश्येत् नान्यनैव कदाचन द्रष्टृदृश्यविभागोऽयं तत्रैवोपशमं व्रजेत्। यदा साक्षी भवेत् बुद्धि विचारादिविवर्जिता साक्षित्वमपि सन्त्यज्य शान्तिः स्फुरति केवलम्। विचारो नाहमित्येव नाहं चित्तं न मे मनः इति निश्चययुक्तस्य बन्धनं न प्रवर्तते। चित्तवृत्तिक्षये यत्र निरोधो नैव साध्यते स्वभावशान्तिसम्पत्तौ तत्त्वबोधः प्रजायते। न मनो न विचारोऽस्ति न भावो न विकल्पना यत्र केवलचैतन्यं स्वप्रकाशं व्यवस्थितम्। विरामे सर्ववृत्तीनां यदा नास्ति निरीक्षक तत्रैव परमं तत्त्वं भैरवं पदमुच्यते। हर्षशोकपरिदेवनां
शोकोदय सम्यक् भावमात्रं विलोकयेत् तत्रैव गलितोऽहं भाव शान्तिरन्तः प्रजायते आनन्देऽपि समुत्पन्ने न लिप्येते कथञ्चन आनन्दस्यापि साक्षित्वे नित्यमानन्दमश्नुते दुःखे सम्प्रतियातेऽपि न क्लिश्येत मनः क्वचित् दुःखमात्रे निरीक्षिते शोकबन्धो विनश्यति क्रोधाग्नौ समुत्पन्ने शक्तिरूपं प्रपश्यति तस्यैव विलये ज्ञाते शिवभावः प्रकाशते भयवेगे समायाते न धावेत् न पलायते भयमूलं निरीक्षन्त अभयत्वं प्रपद्यते रागद्वेषसमुत्थाने भावद्वन्द्वं विलोकयत् द्वन्द्वयोर्विलये शान्ति स्वरूपेण प्रकाशते प्रेम्णि निर्विषये भावे हृदयं यदि विस्तृतं तत्राहङ्कारसङ्कोचः स्वयमेव विनश्यति भक्त्या पूर्णे हृदाकाशे देवभावं निवेशयत् भक्तिभावविलीनत्वात् देवो भूत्वा प्रसीदति कृतज्ञता समायुक्तं यदा चित्तं व्यवस्थितम् अल्पेऽपि महदा भाति पूर्णत्वं तत्र जायते समर्प्य सर्वकर्माणि फलाशाञ्च विवर्जयत् कर्तृत्वं गलति तत्र शान्ति स्फुरति केवलम् यदा किञ्चित् करोमीति निश्चयेन व्यवस्थिता अकिञ्चनत्वभावेन विश्रान्तिं लभते ध्रुवम् शरणागतभावेन यदा चित्तः प्रसीदति नियन्त्रणविनिर्मुक्तं स्वभावं प्रतिपद्यते नास्ति न मे किञ्चित् इति भावो दृढो यदि ममता कल्पनानाशात् भैरवत्वं प्रजायते शून्ये पूर्णे च भावेऽस्मिन् भेदं प्रतिपद्यते शून्यपूर्णैकभावेन चित्तं निश्चलतां व्रजे न त्यागो न ग्रहः कश्चित् न हर्षो न विषादता समत्वे स्थापिते चेतः परमानन्दमश्नुते भावे लीनं मनो यत्र समर्पणपरायणं तत्रैव परमं तत्त्वं शिवं शान्तं
प्रकाशते। सर्वाङ्गशैथिल्यभावे यदा देहो विश्रम्यति तदा स्वभावसम्भूता चेतना स्वयमुद्भवेत्। देहायति जीवजयायति देहायति जीवजयायति। मृत्युस्मरणमात्रेण देहा नित्यं विभावये। क्षणभङ्गुरताज्ञाने भैरव सम्प्रकाशते। क्षणे क्षणे विनश्यन्ति सर्वे भावा निरीक्षिता। अनित्ये संयगालोके नित्यतत्त्वं प्रकाशते। व्योम्नो व्यापकतां ध्यात्वा चित्तं यत्र विलीयते। असीमविस्तृतो तत्र स्वरूपं प्रतिपद्यते। अणुत्वेनात्मभावस्य विश्वमध्ये विचारणम्। अहङ्कारक्षये तत्र शान्तिरन्तः प्रजायते। नादिरन्तो न मध्यं च यत्र चिन्त्यं प्रपश्यति। अनन्तभावनायुक्ते चित्ते मोक्ष प्रजायते। प्रयत्नं सर्वथा त्यक्त्वा स्वभावे संस्थितो भवेत्। अकृतिमस्थितो शान्तो शिवभाव प्रकाशते। सामान्येषु क्रियामध्ये न विशेषं प्रपश्यति। यथा भूतस्थिते चित्ते मुक्तिरेव न संशय। शून्यभावं समालोक्य न किञ्चिदपि चिन्तयेत्। शून्ये विलीयमाने तु पूर्णं तत्त्वं प्रकाशते। पूर्णत्वेन जगत् सर्वं स्वात्मरूपेण पश्यति। अभावभावविलये पूर्णमेवावशिष्यते। वेदकल्पनया हीनं यदा चित्तं व्यवस्थितम् तदा भेदविनिर्मुक्तं तत्त्वमेकं प्रकाशते। साक्षिणमपि सन्त्यज्य यदा साक्ष्यं न विद्यते तदा केवलचैतन्यं निर्विकल्पं प्रकाशते। न मन्त्रं न च ध्यानं नोपायो न च भावना। उपायशून्यभावे तु स्वयं सिद्धं प्रकाशते। न साधक
को न साध्यं च न साधनविकल्पना सर्वकल्पविनिर्मुक्ते भैरवत्वं प्रजायते। न ध्यानं न समाधिश्च न बन्धो न विमोक्षणम् यत्र नास्ति विकल्पोऽपि तत्शिवं परमं पदम्। न किञ्चित् कर्तुमिच्छा न त्यागो नाग्रहः क्वचित् यथा स्थितं तदा तत्त्वं स्वयमेव प्रकाशते।